श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र विद्यते। काण्डद्वयोपपात्ताय कर्म ब्रह्म स्वरूपिणे स्वर्गापवर्गधात्रे च यज्ञेशाय नमो नमः। अस्य श्लोकस्य पदच्छेदः एवं भवति। काण्डद्वयोपपात्ताय समस्तं पदं, तत्र सन्धिः वर्तते। काण्डद्वय उपपात्ताय कर्मब्रह्मस्वरूपिणे स्वर्गापवर्गधात्रे समस्तं पदं, सन्धिविच्छेदः एवं भवेत्। स्वर्ग अपवर्गधात्रे च यज्ञेशाय यज्ञ ईशाय नमः नमः। अस्य अन्वयः एवं भवेत्। अर्थं ज्ञातुम् अन्वयं कुर्मः। काण्डद्वयोपपात्ताय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गधात्रे च यज्ञेशाय नमो नमः। अत्र यज्ञेश्वरस्य प्रार्थना अस्ति। तस्य जन्म अथवा उत्पत्तिः काण्डद्वयस्य घर्षणेन भवति। एवमपि वदन्ति, कर्मकाण्डं ज्ञानकाण्डं चेति काण्डद्वयं। तत्र तस्य यज्ञेश्वरस्य स्थितिः, अग्निदेवस्य स्थितिः वर्तते। कर्मब्रह्मस्वरूपिणे सर्वेषां वैदिककर्मणां ब्रह्मस्वरूपेण वर्तते सः यज्ञेश्वरः। पुनश्च स्वर्ग अपवर्गधात्रे च, स्वर्गस्य अपि दाता अस्ति, अपवर्गस्यापि दाता भवति सः। स्वर्गापवर्गधात्रे च, स्वर्गमपि धरति अपवर्गमपि धरति। तादृशः यज्ञेश्वरः अग्निदेवः अस्ति। तस्मै नमो नमः, प्रणामः। अत्र प्रधानतया अग्निदेवस्य प्रार्थना अस्ति। सः काण्डद्वयात् उत्पन्नः भवति। पुनश्च सर्वेषां वैदिककर्मणां साक्षीरूपेण वर्तते। अपि च स्वर्गम् अपवर्गं धरति सः। तादृशः यज्ञेशः, तस्मै नमो नमः इति अत्र सामान्यः अर्थः विद्यते। एकवारं गायाम। काण्डद्वयोपपात्ताय कर्म ब्रह्म स्वरूपिणे स्वर्गापवर्गधात्रे च यज्ञेशाय नमो नमः। एतस्य श्लोकस्य अभ्यासं कुर्वन्तु। शुभमस्तु। अग्रिमं श्लोकं स्वीकृत्य पुनः आगमिष्यामि। धन्यवादः।